सिंगल साइड में सर्व सोमो भूत्वा रसात्मक अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितं प्राणापत स्मृतिज्ञानपोहानं च वेदेषु सर्वैरहमेव वेद्यं वेद वीमो पुरुषो लोक्य क्षरक्षाक्षरौ एव च क्षर सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेति तारः यो लोकत्रयमाविश्य बिभर्त्य व्यय ईश्वर यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमम् अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वज्ञ सर्वभावे